अथ गोसावित्रीस्तोत्रम्। नारायणं नमस्कृत्य देवीं त्रिभुवनेश्वरीं गोसावित्रीं प्रवक्ष्यामि व्यासेनोक्तां सनातनीम्। यस्य श्रवणमात्रेण सर्वपापैः प्रमुच्यते। गवां निःश्वसितं वेदाः सषडङ्गपदक्रमाः। शिक्षा व्याकरणं छन्दो निरुक्तं ज्योतिषं तथा एतासाम् अग्रशृङ्गेषु इन्द्राविष्णू स्वयं स्थितौ। शिरो ब्रह्मा गुरुस्कन्धे ललाटे वृषभध्वजः। कर्णयोरश्विनौ देवौ चक्षुषोः शशिभास्करौ। दन्तेषु मरुतो देवाः जिह्वायां च सरस्वती। कण्ठे च वरुणो देवो हृदये हव्यवाहनः। उदरे पृथिवी देवी सशैलवनकानना। ककुदिद्यौः सनक्षत्रा पृष्ठे वैवस्वतो यमः। ऊर्वोऽस्तु वसवो देवाः वायुर्जङ्घे समाश्रितः। आदित्यस्त्वाश्रितो वाले साध्याः सर्वाङ्गसन्धिषु। अपाने सर्वतीर्थानि गोमूत्रे जाह्नवी स्वयं। धृतिः पुष्टिः महालक्ष्मीः गोमये संस्थिता सदा। धृतिः पुष्टिः महालक्ष्मीः गोमये संस्थिता सदा। नासिकायां च श्रीदेवी ज्येष्ठा वसति भामिनी। चत्वारः सागराः पूर्णाः गवां ह्येव पयोधरे। खुरमध्येषु गन्धर्वाः खुराग्रे पन्नगाः श्रिताः। खुराणां पश्चिमे भागे ह्यप्सराणां गणाः स्मृताः। श्रोणीतटेषु पितरो रोमलाङ्गूलमाश्रिताः। ऋषयो रोमकूपेषु चर्मण्येव प्रजापतिः। हुंकारे चतुरो वेदाः हुं शब्दे च प्रजापतिः। एवं विष्णुमयं गात्रं तासां गोप्ता स केशवः। एवं विष्णुमयो गात्रं तासां गोप्ता स केशवः। गावो दृष्टा नमस्कृत्य। कृता येन प्रदक्षिणाः प्रदक्षिणीकृता तेन सप्तद्वीपा वसुन्धरा। कामदोग्ध्री स्वयं कामदोग्धा सन्निहिता मता गोग्रासस्य विशेषोऽस्ति हस्तसम्पूर्णमात्रतः। शतब्राह्मणभुक्तेन सममाहुर्युधिष्ठिर शतब्राह्मणभुक्तेन सममाहुर्युधिष्ठिर गोग्रासस्य विशेषोऽस्ति हस्तसम्पूर्णमात्रतः। य इदं पठते नित्यं शृणुयाद्वा समाहितः। य इदं पठते नित्यं शृणुयाद्वा समाहितः। ब्राह्मणो लभते विद्यां क्षत्रियो राज्यमश्नुते वैश्यो धनसमृद्धः स्यात् शूद्रः पापात् प्रमुच्यते। गर्भिणी जनयेत् पुत्रं कन्या भर्तारमाप्नुयात्। सायं प्रातस्तु पठतां शान्तिस्वस्त्ययनं महत्। अहोरात्रकृतैः पापैः तत्क्षणात् परिमुच्यते। फलं तु गोसहस्रस्य इत्युक्तं हि ब्रह्मणा पुरा। गावो मे ह्यग्रतः सन्तु गावो मे सन्तु पृष्ठतः गावो मे हृदये सन्तु गवां मध्ये वसाम्यहम्। सुरभिर्वैष्णवी माता नित्यं विष्णुपदे स्थिता। गोग्रासस्तु मया दत्तः सुरभे प्रतिगृह्यताम्। गावो मे मातरः सर्वाः सर्वे मे पितरो वृषाः। ग्रासमुष्टिं मया दत्तं सुरभि प्रतिगृह्यताम्। फलानां गोसहस्रस्य प्रदानाद् ब्राह्मणोत्तमे सर्वतीर्थाधिकं पुण्यम् इत्युक्तं ब्रह्मणा पुरा। इति श्रीमन्महाभारते भीष्मयुधिष्ठिरसंवादे गोसावित्रीस्तोत्रम्।